भयादतः गावो हदङ्गिरे तस्मात् जाता अजावय यत् पुरुषं व्यजदो कथिताव्यकल्पयन् मुखं मच्चकौ बाहुरूपादौ ब्राह्मण्योद्यमकमादि बाहुराजन्यकृताः पूर्वोदक्षयद्वैर्यः पद्यागुं सूत्रो अजायत चक्रमात्मनसो जातः चक्रसूर्यो अजायत मुखादिश्चाग्निश्च प्राणाद्वायुरजायत नास्या आसीदन्तरिक्षं तेज्ञौद्यौष्टमवर्तनं पद्याङ्को निर्जितश्रोत्रात् तथा लोकागुम्मकल्पयन् वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तव तत्तुकाय सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विवदन्यधास्ते दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रनुतश्च तत्रः तमेवं विद्वान् अमृतय्य भवते नान्यः पन्थ अयना विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि सर्वाणि क्रमान्यासन् चेहनाकं महिमानदन्ते यत्र पूर्वे साध्य